ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुर्जटां मण्डलं रामचन्द्रं श्रीराम श्रीराम आद्य गुरु मम परम दैवतम मम आयुष्य विलंबेन प्राप्तो किंतु मम आलंबभवत आमरण श्रीराम नाम सत्वगुणानां तेजोमयी मूर्ति भवद्भिः कदा दृष्टः सः कियान् सुदृढः स्वस्थः मम तु केवलं बलपूर्णं शरीरं बुभुक्षा बहु जायते उदरे भवन्तः जानन्ति मम माता मत्कृते किं किं न कृतवती एकदा अहं बहु बुभुक्षितः आसम् सा मत्कृते खादनस्य व्यवस्थां कर्तुं गतवती मया बहिः रुचिदृष्टं किमपि चखास्ति तत् फलं प्राप्तुं मया कूर्दनं कृतं किन्तु तत् लसन् फलं दूरे दूरे आसीत् अहं यस्य पृष्ठे धावन् आसम् सः तु सूर्यः एव आसीत् मां रक्षितुं मम पिता पवनदेवः तत्र सम्प्राप्तः अनन्तरं राहुः चिन्तयत् सूर्यः तु तस्य ग्रहणभोजनं सः क्रुद्धः जातः इन्द्रः अपि सर्वं ज्ञातवान् तस्य हस्तात् वज्रसहसा मुक्तः जातः अपि च मम उपरि आघातः कृतः ततः प्रभृति अहं हनुमान् इति नाम्ना प्रसिद्धः सर्वे वाली जानन्ति उत्तम तस्य यमल भ्राता सुग्रीवः वाली बहु निर्दयः अमानुषः च प्रथमम् अपहरणं सुग्रीवपत्न्या वालिना एव कृतम् अनन्तरं सुग्रीवः तस्य राज्यातः निष्कासितः राज्यं विना पत्नीं विना वने भ्रमणत्तेन द्वौ अभूतपूर्वो मानवो दृष्टौ स इयान् भीतः यत् यः कोऽपि अपरिचितः स वालिना प्रेषितौ शत्रुः एव स्यात् इति चिन्तनं तौ द्वौ मानवौ सत्यमेव अभूतपूर्वौ तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेत्रान्नो रघुत्तमौ बाणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ भवन्तः न जानन्ति यदा अहं तयोः पुत्रः गतवान् ताभ्यां सह वार्तालापं तदा मया ज्ञातम् एतयोः अतीव स्थिरबुद्धिः एतयोः वाणी साक्षात् अमृतमधुरा एतयोः समीपे आभूषणानि अपि न सन्ति वल्कलानि तयोः शरीरे अलङ्कारिकानि एकं श्लोकं स्मरामि तयोः कृते ऐश्वर्यस्य विभूषणं सुजनतां शौर्यस्य वात्सल्यमः ज्ञानस्य पशमः कुलस्य विनयो वित्रस्य पात्रे व्ययः अक्रोधस्तपस क्षमा बलवतां धर्मस्य निर्व्याजता सर्वेषामपि सर्वकारणमिदं शीलं परं भूषणम् अहं तु तस्य सेवां सज्जीभूतो न जाने अहं तस्य दासो भवे मम सन्देशं श्रुत्वा रामन् किम् अवदत् जानन्ति सौम्य एतावती वार्तालापे एकोऽपि भाषा प्रमादः न अभवत् विद्वान् दृश्यते रामेण अहं विद्वान् इति सम्बोधितः
मत्कृते तु सा पदवी एव आसीत्। तेन मम वाण्या परीक्षा कृता, मम दूतत्वम् अभिज्ञातम्। तत्क्षणे अहं चिन्तितवान्, शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। श्रीराम राम रघुनन्दन राम राम, श्रीराम राम भरताग्रज राम राम, श्रीराम राम रणकर्कश राम, श्रीराम राम शरणं भव राम राम। नमो नमः। प्रथम गणान्तर्गतः मम दलस्य नाम वासविशक्तिः इति अस्ति। प्रस्तुति करोमि रामपञ्चायतनस्य प्रसङ्गाधारितः एकपात्राभिनयः, यस्य विषयः अस्ति पतिव्रतायाः अग्निदिव्यम् एकपत्नीव्रतधारकस्य योग्यसमर्थनम्। मातः शुभवार्ता शुभवार्ता। अमावस्या पूर्णिमा अग्रेसरा अभवत्। प्रभुरामेण रावणः हतः, पापस्य पराभवः पुण्येन कृतः। किमेतावदेव? आम् मातः आम्, एतत् सत्यमेव। विभीषणः स्वयमेव तव प्रेषणाय व्यवस्थां कर्तुम् अत्र आगमिष्यति। हनुमत्, अहम् अतीव उपकृता अस्मि। मातः, मया सङ्कोचम् अनुभूयते। एतदर्थं कृपया न प्रशंसय। पश्यतु, आगच्छतु। विभीषणेन सह वयं रणभूमिं गच्छामः। किमेतत् सत्यमेव? एषा मम प्राणप्रिया सीता दृश्यते। अतीव कृशा, किन्तु मुग्धेः तेजः तस्याः मुखपटले भासते। किं सा कुशलिनी अस्ति? किम् एतत् स्वसम्भाषणम् अहं तां निवेदयितुं शक्नोमि? शब्दानां स्तम्भनं किमर्थं भूयते? किम् एषा मम निशब्दावस्था तेन अवगम्यते? हे सीते, रावणस्य उपरि दर्शितं पराक्रमं मया केवलं तदर्थम् अक्रियत्, एतत् तव अवगमनम् उचितं न अस्ति। रावणस्य बन्धनात् मुक्तायाः तव स्वीकरणम् अहम् अनायासेन कथं करिष्यामि? परपुरुषः रावणः त्वाम् अस्पृशत्। हे राम, तापिकायाः दाहकाग्निं पतितवती सा दृश्यते। कृपया अलं शब्दप्रहारेण। रावणस्य स्पर्शः किं स्वेच्छया अभवत्? तत् मम दुर्दैवम् आसीत्। अहं कदापि तव अतिरिक्तं न कस्यपि पुरुषस्य चिन्तनम् अकरवम्। यदि हनुमता तव एषः विचारः मां प्राज्ञं निवेदितः, तर्हि तत्रैव अहं प्राणत्यागम् अकरवम्। यथा गजेन अनाथबकुलवृक्षस्य उपरि स्वशृङ्गा प्रहारं कृत्वा येन प्रकारेण तस्य शुभ्रपुष्पाणां वर्षावः क्रियते, तथा एषा मम भ्रातृजाया रोदिति। बन्धो मा एवं कुर्यात्। यथा विद्युलतायाः भयभीतं भूत्वा स्वरक्षणाय आश्रयप्राप्त्यनन्तरं तत्रैव धरित्री भग्ना भवति, तादृशी मातुः अवस्था प्रतीयते। हे लक्ष्मण, कृपया अग्नेः सिद्धितां कुरु। मम पत्युः शब्देभ्यः निश्चितमेव अग्नेः शीतलः भविष्यति। अग्निं सिद्धयतु, अग्निं सिद्धयतु। हे राम, एषा तव कठोरमुद्रा किमर्थं प्रतीयते? नेत्रे निमील्य भवान् एतत् कठिनसमये किमर्थं मौनं धारयति? हे लक्ष्मण, कृपया अग्नेः सिद्ध्यतां कुरु। हे प्रभो, लङ्कादहनसमये येन सामर्थ्येन अहम् अरक्षये, तत् सामर्थ्यम् अत्र प्रकटीभवेत्।
निर्यते यदि रामात् मम चित्तस्य सन्निपातं किञ्चिदपि न अभवत् तर्हि हे विश्वसे साक्षिणि हे शुद्धिदात्री भवती मां रक्षतु। यदि अहम् अमृता अस्मि तर्हि अहं भस्मीभूता स्यामि। मे रामः सदा विजयते, सत्यं सदा विजयते। हे सीते, हे मम प्राणप्रिय सीते, किं त्वं कुशलिनी? तव पुण्यकर्मणः शुद्धतायाः एषः आविष्कारः अस्ति। अयि सीते, रावणस्य उपरि मया कृतः पराक्रमः तु तस्य शरीरस्य उपरि विजयः आसीत्, किन्तु एषः तव विजयस्तु मनसः उपरि अस्ति। आं भ्रातः, यदा रावणे तस्याः हरणं कृतं तदा अनेकवारं द्वया सीतायुकृतस्य विलापस्य अहं साक्षी अस्मि। अल्पसमयपूर्वं तव परुष्वाण्या अहं विस्मितः अभवम्, किन्तु अहं न कदापि मन्ये यत् तव शोकः वंशाभिमानं प्रत्यानिवर्तितुम् आसीत्। यदि तस्मै कारणाय तु न अपेक्षितोऽपि। आं लक्ष्मण, अनिच्छाभूतस्य स्पर्शस्य पापम् अहं न कदापि मन्ये। किं युष्माभिः न ज्ञायते यत् अहिल्या मम पदस्पर्शात् शापमुक्ता अभवत्। विराट् अपि मम समक्षे सीताम् अस्पृशत्। अहम् अजानामि यत् रावणः कदापि तस्य मर्यादाः उल्लङ्घनं न करिष्यति। ते कल्याणी, निन्दायाः तव मुक्तिं कर्तुं मया एषा भूमिका अवधारिता। निन्दायाः विशालता व्यक्तेः महतां दर्शयति, किन्तु अतिमात्रेण क्रियमाणा सा निन्दा व्यक्तेः मरणमपि समीपम् आनयति। केवलं निन्दायाः शमनकारणात् तव प्रमाणीकरणस्य आवश्यकता आसीत्। निन्दायाः तव सम्मानं रक्षितुं तथैव लोककल्याणतत्परः अहं लोकानां पुरतः तेषाम् एतस्याः मूलप्रवृत्तेः तान् प्रत्यानिवर्तितुं तेषां समक्षे उदाहरणं स्थापितुम् एतत् कृतवान्। हे सीते, त्वं मत् न कदापि भिन्ना अभवः, न भिन्ना असि, न कदापि भिन्ना भविष्यसि। नातिचरामि अनेन कथनेन आवां वचनबद्धौ हे सहचारिणि। लोककल्याणाय सदैव स्मर्यन्ते नः प्रत्युपमानानि चरित्राणि। धन्यवाद। नादपाश अहं वने वसामि, अरण्यम् एव मम गृहम्, अरण्यम् एव मम गृहम्। अहम् एका वनवासी महिला। एषः मम लघुः कुटीरः। एतस्मिन् कुटीरे सर्वत्र मम प्रभु श्रीरामस्य एव वासः अस्ति। मम बाल्यकाले राजा दशरथस्य पुत्रं द्रष्टुं पितुः समीपे साग्रहनिवेदनं कृत्वा अयोध्या परमपावनभूमिं प्राप्तवती। तत्र बालः रामः स्वस्य मातुः आचले आसीत्। तं दृष्ट्वा बालरूपी रामाय स्पर्शकरणाय मनसि प्रबल इच्छा जागृता। तदा शनैः शनैः तस्य समीपे गतवती। तदा प्रभु रामस्य लघुः पावनेन हस्तस्य स्पर्शं जातम्। अहो अद्भुतं प्रभोः स्पर्शम्। यदा स्पर्शम् अभवत् तदा भावना जागृता, मनसि ध्वनिः आगता। यदा प्रभुम् अहं कथयामि तदा प्रभुः निश्चयेन मम कुटीरे आगत्य मह्यं दर्शनं दास्यति। इदानीं पर्यन्तम् अहं प्रत्येकक्षणं प्रभोः दर्शनस्य मम कुटीरे प्रतीक्षां करोमि। नितरां तपश्चर्ये मग्नाः भवामि स्म। एतस्मात् कारणात् ग्रामवासिनः मह्यं ग्रामात् बहिः उच्यते। तदा आरभ्य अहम् एतस्मिन् कुटीरे आगतवती। अहोरात्र प्रभोः नामस्मरणे एतावत् लीनं भवामि स्म। यत् न ज्ञातवती कदा अहं वृद्धा जाता। प्रतिदिनं
नित्यं प्रातःकार्ये समाप्य प्रभोः स्मरणं करोमि स्म। एतदवलोक्य जनाः वदन्ति प्रभोः कदापि तव कुटीरे न आगमिष्यति एव। परं मम दृढविश्वासः यत् भगवान् अवश्य मम कुटीरे आगमिष्यति एव। एषः विश्वासः प्रतिदिनं प्रेम वात्सल्य वर्धयति स्म। अरे एतत् किं दृश्यते मया? तत्र मम प्रभुः आगच्छति। किम् एतत् सत्यम्? आम्, एतत् सत्यं खलु। सः श्रीरामः एव। आगच्छ प्रभुः आगच्छ। मम कुटीरे युष्माकं स्वागतम् अस्ति। शबर्याः कुटीरे भगवान् श्रीरामचन्द्रस्य स्वागतम् अस्ति। भवतः चरणस्पर्शेन एषः कुटीरः पावनाः पवित्राः अभवत्। अहं धन्या अस्मि प्रभु। मम अहो भाग्यं यत् मम कुटीरे स्वयं प्रभु श्रीरामस्य आगमनम् अभवत्। भगवान् त्वं स्वयमेव आगतवान्। अरे अहं तु केवलं वार्तां करोमि। प्रभु कृपया आसनं स्वीकुरु। अत्र उपविश अहं शीघ्रं शीतलं जलम् आनयामि। बुभुक्षा जाता, किमपि खादितुं ददातु। निश्चयेन प्रभु, शीघ्र आनयामि। एतत् किं? खादितुं तु किमपि नास्ति। चिरात् तपश्चर्यात् प्रभु मम गृहे आगतवान् अस्ति। परं मम गृहे तु किम् अपि नास्ति। आम्, अहं भगवते बदरफलानि ददामि। परम् अहं कथं जातुं शक्नोमि? एतत् फलं मधुरम् अस्ति वा नास्ति अस्तु। स्वयमेव अहं खादितुं पश्यामि। तदनन्तरं प्रत्येकबदरीफलं खादित्वा उच्छिष्टं कृत्वा मम प्राणप्रिये अहं फलं मम प्राणप्रिये ददामि। अधुना मम तपश्चर्या सफला अभवत् प्रभो श्रीरामस्य दर्शनेन।
सहायता कुरुतम् इण्डवे धानं स्थापयितु आम् ईदृशम् एवमेव इण्डवे दानं कुद्रिष्यामः तत्पदात् तण्डुलान् निष्कास्यामः ओदनं भक्ष्यामः नवकुशौ ओदनं खादिष्यतः ओदनं खादिष्यतः न अरे अरे एतावत् न माता कुद्रिष्यति आम् अलं किञ्चित् आम् युवयोः लघु लघु हस्तौ युवां कथं करिष्यतः अधुना मा करोतु इदानीं युवां गच्छतम् अधुना गजेन सह खेलतु अरे पश्य भवतः मित्रम् आनयति हरि कुश त्वं पापं तण्डुलान् खादिष्यसि मा खादतु गच्छ गजेन सह खेलतु पश्यतु प्रथमः कः आगच्छति आगच्छ पुत्रम् आम् अरे लवः विजयी भवति अरे मम कुशः पतति लव आगत्वा कुशः उत्तिष्ठतु पश्य सः रोदति पठामि रामः वनवास अनन्तरम् अयोध्यां प्रति निवृत्य तत्पश्चात् राज्याभिषेकः अपि अभवत्। एकदा रामः लक्ष्मणः च परस्परं संवादं कृतः। तयोः एषः संवादः अहम् अत्र प्रदर्शयामि। भोः लक्ष्मण, किम् अभवत्? किं चिन्तयसि? किमपि न चिन्तयामि भ्रातः, किन्तु मनसि एकः सन्देहः अस्ति। सन्देहः? कः सन्देहः? अस्माकं मन्त्रिवर्यः आर्यसुमन्त्रः कथयति यत् भवान् भगवतः विष्णुः अंशः अस्ति, तथा माता सीता भगवत्याः लक्ष्मेः अंशः अस्ति। किम् आर्यसुमन्त्रेण केवलम् एतदेव कथितं यत् अहं भगवान् विष्णुः अंशः? एतद् न कथितं यत् सर्वप्राणिमात्रयोः शरीरे भगवतः निवासः अस्ति। न कथितं भ्रातः। यदि त्वं दिव्यदृष्ट्या द्रष्टुं शक्नोषि तर्हि जानासि यत् त्वमपि भगवान् असि। पश्य, यदि वयं बहुषु घटेषु जलं पूरयित्वा सूर्यबिम्बं पश्यामः तर्हि सर्वेषु घटेषु एकः एव सूर्यः दृश्यते। यं सूर्यं त्वम् आकाशे पश्यसि तं सूर्यं घटे अपि। किन्तु केवलम् एषः एव सन्देहः न वर्तते, अन्यः प्रश्नाः अपि सन्ति। आर्यसुमन्त्रेण एतदपि कथितं यत् माता सीता अजानत् यत् तया वनवासः भोक्तः। अस्माकं तातः अपि तस्य भविष्यः विषये पूर्वमेव अजानत्, तथापि सः किमर्थं दुःखम् अनुभवत्? एषः एव अस्य शरीरस्य गुणः। अस्मिन् शरीरे वसतः मनः सुख-दुःखस्य पीडा-प्रसन्नतायाः वाहकः। भगवान् अस्य मनस्य साहाय्येन एव मनुष्यं परीक्षितये। यदि मनुष्यः भविष्यं जानाति अथवा न इति महत्त्वपूर्णं नास्ति। योग्यः साधनाय कः अपि त्रिकालदर्शी भविष्यति।
यातः मया तु मन्यते यद् भविष्यस्य ज्ञानं महत्त्वपूर्णमेव। अग्रे किं भविष्यति अस्य जिज्ञासा प्रत्येकमनुष्यस्य मनसि अस्ति। यदि एतत् ज्ञानं महत्त्वपूर्णं न, तर्हि किं महत्त्वपूर्णं वर्तते? लक्ष्मणः सुखदुःखयोः समये मनुष्यस्य वर्तनं महत्त्वपूर्णं वर्तते। मनुष्यः जानाति यत् एषः दुःखभावना अस्ति, तथापि सः स्वकर्तव्यं करोति एव। सः स्वकार्यस्य परित्यागं न करोति। यद् अस्माकं भविष्ये लिखितं तद् भविष्यति एव, किन्तु तस्य स्वीकारं कृत्वा उचित आचरणं कर्तव्यम्। एतदेव महत्त्वपूर्णम्। अस्माकं तातः भविष्यस्य विषये अजानत्, तथापि सः स्वकर्तव्यं धर्माचरणं न अत्यजत्। एतदेव तस्य महानता। सीतया अपि भविष्य विषये ज्ञात्वा मर्यादा न त्यक्त्वा। एषः एव तस्याः महत्ता। तस्याः कर्तव्यपालने तया महान् त्यागः कृतः। अतः एव वदामि, भविष्यविषये ज्ञातुं मा प्रयतत। वर्तमानविषये चिन्तया कर्तव्यं